अस्यां संस्कृत ईपीजी पाठशालायां भवतां स्वागतम्। अहमस्मि डॉक्टर सुदर्शनन् सुन्दरराजः। नवदेहलीस्थ श्री लाल बहदूर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य मानितविश्वविद्यालयस्य दर्शनसंकायान्तर्गत विशिष्टाद्वैत वेदान्त विभागस्य सहायकाचार्यः। अद्य वयं पाठशालायां चार्वाकदर्शनम् अधिकृत्य अध्ययनं करिष्यामः। चार्वाकदर्शनस्य इतिहासः, चार्वाकदर्शनस्य साहित्यिकग्रन्थाः, चार्वाकदर्शनस्य ज्ञानमीमांसा, चार्वाकदर्शनस्य प्रमाणमीमांसा इत्यादि विषयेषु अध्ययनं करिष्यामः। आदौ चार्वाकदर्शनस्य परिचयः अपेक्षितः भवति। यतोहि यथा नद्यादिषु अस्माभिः स्नानार्थम् अवतरणं क्रियते तदानीम् अवतारिकात्वेन तत्र सोपानानाम् अपेक्षा यथा भवति तद्वत् कस्यचिदपि दर्शनस्य अध्ययनात् पूर्वं तस्य दर्शनस्य परिचयः एव तत्र सोपानकार्यं करोति। तेन हि सुगमेन सुलभेन तस्य दर्शनस्य सम्पूर्णस्यापि अवगमनम् अस्माभिः कर्तुं शक्यते। तत्र चार्वाकदर्शनस्य परिचयः इदानीं प्रस्तूयते। तत्र भारतीयदर्शनानि तत्र द्विविधानि मतानि सन्ति। विश्वस्मिन् अनेकानि दर्शनानि सन्ति। तत्र तानि दर्शनानि भारतीयदर्शनानि, पाश्चात्यदर्शनानि इति अस्माभिः विवक्तुं शक्यते। तत्र विशेषतः भारतीयदर्शनानि द्विविधानि भवन्ति। तत्र आस्तिकदर्शनानि, नास्तिकदर्शनानि इति। तत्र आस्तिकदर्शनानि तत्र भवन्ति साङ्ख्ययोग, न्याय, मीमांसादीनि। एवं नास्तिकदर्शनानि भवन्ति चार्वाकजैनबौद्धाः। तत्र अस्यां पाठशालायां वयं चार्वाकदर्शनम् अधिकृत्य अध्ययनं करिष्यामः। तत्र चार्वाकदर्शनं नास्तिकदर्शनस्य अन्तर्गतम् एकं दर्शनं भवति। इदं तावत् नास्तिकदर्शनेषु आदिमं स्थानं वहति। यतोहि इदं दर्शनं न कस्यचित् उपदेशमन्तरापि सुलभेन सर्वस्यापि अवगमनयोग्यं भवति। तथा च इदं चार्वाकदर्शनं भौतिकवाददर्शनम् उच्यते। कुत इति चेत् तत्र लोके ये भोगाः सन्ति तेष्वेव जनान् इदं दर्शनं प्रेरयति इत्यतः भोगवादस्य दर्शनम् इति वक्तुं शक्यते। इदमेव दर्शनं चार्वाकदर्शनम् इत्युच्यते। इदमेव दर्शनं बार्हस्पत्यं दर्शनम् इत्युच्यते। इदमेव दर्शनं लोकायतिकं दर्शनम् उच्यते, लोकायतं दर्शनम् इति वा उच्यते। एवम् अनेकानि नामानि अस्य दर्शनस्य भवन्ति। तत्र चार्वाकशब्दस्य अर्थः कः स्यात् इति पश्यामः। तत्र चर्व अदनेति धातोः तावत् निष्पन्नः अयं चार्वाकशब्दः। तथा च अस्य चर्व अदनेति धातोः अत्र कः सम्बन्धः इति चेत् उच्यते तत्र यथा वैदिकेषु दर्शनेषु लोकपरलोकादीनि यथा प्रतिपादितानि सन्ति तेषां च अर्जने कर्मणाम् उपयोगेन यथा फलानां प्राप्तिः भवति तादृशकर्मणां परित्यागेन इहैव लोके चर्वणभक्षणेष्वेव ये रमन्ते ते तावत् चार्वाकाः इत्युच्यन्ते। तथा च इदं वाक्यम् अत्र उच्यते, परोक्षजातं पुण्यपापादिकं ये तत्त्वतो न मन्यन्ते किन्तु चर्वणभक्षणेष्वेव रमन्ते ते चार्वाकाः इति हेमचन्द्रः वदति। तत्र चारुवाक् इत्यनेनापि रमणीयार्थः कश्चन अर्थः येन शब्दविशेषेण यस्मिन् दर्शने वा उच्यते, येन सर्वस्यापि जनस्य सुखम् अनुभूयते श्रवणेनैव, तादृशं यद् दर्शनं भवति तत् चार्वाकदर्शनम् इति वक्तुं शक्यते। तत्र चार्वाकः किं व्यक्तिविशेषः उत शब्दविशेषो वा इति चेत् उभयतापि अस्माभिः गृहीतुं शक्यते। चार्वाकः कश्चित् व्यक्तिविशेषः पुरा काले आसीत् इत्यपि ज्ञायते। एवमेव चारुवाक् रमणीयार्थः कश्चन अर्थः अस्मिन् शास्त्रे प्रतिपाद्यते, अतः इदं दर्शनं चार्वाकदर्शनम् उच्यते इत्यपि अस्माभिरवगम्यते। तत्र किं प्रमाणं? तत्र चार्वाकः नाम कश्चित् उपदेष्टा अस्य दर्शनस्य आसीत् इति चेत् महाभारते दुर्योधनस्य सखात्वेन कश्चित् चार्वाकनामानः कश्चित् स्मर्यते। तदा च अयं श्लोकः तत्र प्रमाणं भवति। राजानं ब्रह्मणश्छद्मा चार्वाको राक्षसो ब्रवीत् तत्र दुर्योधनसखा भिक्षुरूपेण संवृतः साक्षः शिखी त्रिदण्डी च धृष्टो विगतसाध्वसः। एवमेव चार्वी शब्दरूपेणापि चार्वाकस्य ग्रहणं भवति। चार्वी शब्दस्य अर्थः भवति
बुद्ध्यर्थकचार्वीशब्दसम्बन्धात् चार्वीशब्दस्य अयमर्थः भवति। तथा च चार्वीशब्देनापि चार्वाकशब्दस्य बोधः भवति। चार्वीशब्दस्य अर्थः भवति बुद्धिः। तथा च बुद्ध्यर्थकसम्बन्धात् तत्सम्बन्धी आचार्योऽपि चार्वी इत्युच्यते। तेन चार्वाकः अर्थात् बुद्धियुक्तः कश्चित् इत्येवं रूपेणापि तत्र अर्थकरणं कर्तुं शक्यते। केचन इदं दर्शनं बृहस्पतिना प्रोक्तम् इत्युक्त्वा इदं दर्शनं बार्हस्पत्यदर्शनम् इति वदन्ति। एवं कः बृहस्पतिः इति अस्माभिः आलोचिते सति सः देवगुरुः बृहस्पतिः नूनं न स्यात्। कुत इति चेत् तस्य वैदिकमार्ग अनुसारित्वात् कश्चित् अन्य एव बृहस्पति नाम व्यक्तिः इदं दर्शनं प्रवर्तयेत् इति वक्तुं शक्यते। अन्ये केचन दार्शनिकाः एवं वदन्ति यत् बृहस्पतेः शिष्याः आसन् ते एव इदं दर्शनं प्रावर्तयन् इति वदन्ति। तेन बृहस्पतिः तत्सम्बन्धिनः ये शिष्याः आसन् अस्य दर्शनस्य ते सर्वेपि बृहस्पतिशब्देनैव अन्तर्भावयितुं शक्यते। तेन इदं दर्शनं बार्हस्पत्यदर्शनम् इति नाम्नापि विख्यातं सञ्जातम्। अस्य दर्शनस्य लोकायतं लोकायतिकं वा इति नामकरणं कथं जातम् इति चेत् इदं दर्शनं लोके आधिक्येन अधिगतं सञ्जातं। लोके आधिक्येन अधिगतत्वात् सर्वैः सर्वत्र इदं दर्शनं व्याप्तम् इत्यतः इदं दर्शनं लोकायतं दर्शनं लोकायतिकं दर्शनं वा उक्तं वर्तते। प्रायः अस्य दर्शनस्य भोगपरत्वात् भोगवादप्रतिपादकं शास्त्रं, संशयपरत्वात् संशयप्रतिपादकं शास्त्रम्, एवं तत्र जडादिभूतानामेव जगत्कारणत्वप्रतिपादनात् जडत्ववादप्रतिपादकं शास्त्रम् इति अनेकानि नामानि तत्र परिकल्पयितुं शक्यन्ते। चार्वाकदर्शनस्य आविर्भावः। इदानीं चार्वाकदर्शनस्य आविर्भावविषये तत्र पश्यामः। यत्किमपि दर्शनं लोके दृश्यमानं किञ्चित् आविर्भावकालमुखेनैव लोके विकसति। तेन यथा शास्त्रेषु उच्यते वैदिकशास्त्राणि अनादीनि, एवं तत्र लौकिकशास्त्रेष्वपि साङ्ख्ययोगादिशास्त्राणि तत्र आद्यानि भवन्ति इति यथा दर्शनान्तरेषु तेषां प्राचीनत्वम् उच्यते, तथा चार्वाकदर्शनस्य का स्थितिः इति विचारिते सति एवम् अस्माभिः ज्ञातुं शक्यते। इदं दर्शनं तावत् प्रामुख्येन कामपुरुषार्थस्य एवं तदनुसारी तस्य उपयोगाय अर्थपुमर्थस्य च अत्यन्तम् अपेक्षितत्वात् कामार्थपुरुषार्थम् अधिकृत्य इदं शास्त्रं प्रवर्तते। अतः यदा कामस्य अवतरणं जातं स्यात्, यथा अर्थस्य वा उपयोगः जातः, तदानीमारभ्य अस्य शास्त्रस्य आविर्भावः जातः इति अस्माभिः वक्तुं शक्यते। तथा च तत्र आस्तिकानि दर्शनान्यपि एवमेव वदन्ति। यद्यपि तेषु दर्शनेषु आचार्याः श्रूयन्ते, तेन मुखेन तानि दर्शनानि तत्तत्काले प्रवर्तितानि शङ्कररामानुजप्रभृतिभिः इति उच्यते, तथापि यदि सूक्ष्मेक्षिकया वयं पश्यामः तानि दर्शनान्यपि वेदमूलत्वात् अनादीनि इत्येव तैः तत्र प्रतिष्ठाप्यन्ते। तथा च कश्चन आचार्यविशेषेण भगवता वा तादृशं दर्शनं यत् लोके नष्टप्रायमेव भवति, तस्य उद्धारः तावत् तैः आचार्यैः कृतं वर्तते इत्येव तैरपि उच्यते। एवं च अस्य दर्शनस्य का गतिरिति चेत् उच्यते, इदं दर्शनमपि यथा सृष्टिः सञ्जाता तदा आरभ्य अस्य सत्वं वर्तते इति अस्माभिः वक्तुं शक्यते। तथा यदा अन्यदर्शनेषु जैनदर्शनस्य जिनः, बौद्धदर्शनस्य बुद्धः इत्येवमादिरूपेण आचार्याणां नामानि श्रूयन्ते, तथा अस्य दर्शनस्य तथा विख्यातिः नास्ति। अथापि बृहस्पतिप्रतिपादितत्वात् बार्हस्पत्यम्, एवं चार्वाकनाम कश्चित् व्यक्तिः प्रत्यपादयत् इत्यतः चार्वाकदर्शनम् इत्येवं रूपेण कल्प्यते। अत्र किं प्रमाणं स्यात् इति चेत् तत्र बार्हस्पत्यसूत्रम् इति
ग्रन्थविशेषः पुराकाले आसीत् यत् चार्वाकदर्शनस्य पोषकमासीत् इति अन्येषु ग्रन्थेषु उपलभ्यते। यद्यपि भार्गस्पत्यसूत्रं सम्पूर्णमपि अद्यत्वे नोपलभ्यते, तथापि प्रकीर्णानि सूत्राणि तत्र तत्र आस्तिकग्रन्थेषु यथा चार्वाकदर्शनस्य खण्डनं क्रियते तत्र तत्र स्थलेषु एतेषां सूत्राणां तत्र प्रदर्शनं कृतं वर्तते। तेषां सङ्कलनेन अस्माभिः एतेषां सूत्राणां सङ्कलनमपि कर्तुं शक्यते, येन अस्य दर्शनस्य किं स्वरूपम् इति वयं ज्ञातुं प्रभवामः। यद्यपि सम्पूर्णम् अस्य दर्शनस्य स्वरूपं ज्ञातुं न प्रभवामः, अथापि तेन मुखेन अस्य यः स्थौल्यार्थः भवति दर्शनस्य, सः अर्थः अस्माभिः ज्ञातुम् अवश्यमेव शक्यते। वस्तुतः इदं दर्शनम् अनादि इत्येव वक्तव्यं। कुत इति चेत् पूर्वमेव अस्माभिः हेतवः दृष्टाः आसन् यत् कामरूपपुरुषार्थस्य एवं तत्सहकारी अर्थरूपपुरुषार्थस्य समर्थनात् अस्मिन् दर्शने तौ पुरुषार्थौ अनादिकालादेव वर्तमानौ वर्तेते। अतः तेषां प्रतिपादकत्वात् इदं दर्शनमपि अनादि एव। अथापि प्रवर्तनमुखेन यदि पश्यामः अस्य दर्शनस्य अस्मिन् जगति यदा विकासः प्रचारः सञ्जात इति, तदानीम् अस्माभिः वक्तुं शक्यते ईशापूर्वीय 15 शताब्द्यां यास्कनिरुक्तौ अपि तत्र नास्तिकानां विषये विचारः वर्तते, नास्तिकानाम् उल्लेखः वर्तते। तथा च वर्णिका भागुरी लोकायतस्य इति भागुरीनामा कश्चित् तावत् व्याख्यानम् एतेषां सूत्राणाम् अकरोत्। तेन अस्य दर्शनस्य ग्रन्थमुखेनापि प्रकाशः सञ्जातः इति अस्माभिः ज्ञातुं शक्यते, किन्तु सा भागुरी नाम्नी टीका अद्यत्वे नोपलभ्यते। अतः अस्माभिः वक्तुं शक्यते यत् ईशापूर्वीये 15 शताब्द्याः पूर्वमपि चार्वाकदर्शनस्य प्रचारः लोके आसीदिति। एवमपि तत्र रामायणादिष्वपि लोकायतिकब्राह्मणानां विषये उल्लेखः प्राप्यते। तथा च इदम् अत्र प्रमाणं भवति, क्वचिन्न लोकायतिकान् ब्राह्मणान् स्थातसेवसे इति तद्वाक्यं भवति। तत्र हि लोकायतिकब्राह्मणानां तदानीं रामायणकालेपि सत्वं ज्ञायते। तथा च इदं दर्शनं किम् अनादिकालादेव प्रवर्तमानं, किम् अन्यैः अन्यथा कृतं वा इति चेत् तथापि अस्माभिः अनुभवितुं शक्यते। कुत इति चेत् वेदेष्वेव क्वचित् स्थलेषु चार्वाकदर्शनस्यापि प्रतीतिः दृश्यते। कुत इति चेत् तत्र चान्दोग्यतैत्तिरीयादिषु उपनिषत्सु वाक्यानि उपलभ्यन्ते, यथा असद्वा इदमग्र आसीत् सतो वै तदजायत इत्यादिषु स्थलेषु असत् इत्यनेन जडस्य प्रतीतिः जायते, सत् इत्यनेन चैतन्यस्य प्रतीतिः जायते। अतः जडसृष्टिवादस्य उल्लेखः वेदेपि सम्प्राप्यते। तत्र कठोपनिषद्यपि यमनचिकेतसंवादे चार्वाकदर्शनस्य उल्लेखः प्राप्यते। अर्थात् साक्षात् चार्वाकनाम्ना न, तथापि तत्र भौतिकवादस्य प्रतिपादनपरत्वेन, संशयवादस्य प्रतिपादनमुखेन, नियतिः यदृच्छावादस्य प्रतिपादनमुखत्वेन अस्य दर्शनस्य उल्लेखः प्राप्यते इति अस्माभिः नूनं वक्तुं शक्यते। तथा च अयं मन्त्रः अत्र प्रमाणं भवति। येयं प्रेते विचिकित्सा मनुष्ये अस्तीत्येके नायमस्तीति चैके एतद्विद्याम् अनुशिष्टा त्वयाहं वराणाम् एष वरस्तृतीयः इति। तथा च अत्र किं लोकः अस्ति, लोकः नास्ति इत्येवं मुखेन विचाराणां सत्वेन तदानीन्तनकालेपि एतेषां विषयेषु जनानां जिज्ञासा आसीदिति ज्ञातुं शक्यते। तथा च स्वभाववादस्य, भूतवादस्य एवं सुखदुःखहेतोः किं कारणम् इत्यादि विषयेषु ये विचाराः अत्र कृताः वर्तन्ते, तेन मुखेन चार्वाकदर्शने या विचारसरणिः वर्तते सा एव अत्रापि प्राप्यते इति नूनं वक्तुं शक्यते। वेदेपि श्वेताश्वतरोपनिषदपि चार्वाकदर्शनस्य स्फूर्तिः, चार्वाकदर्शनस्य सङ्केतः वर्तते इति वक्तुं शक्यते। एवमेव वैदिकसाहित्येषु अपि अस्माभिः ज्ञातुं शक्यते स्वेच्छाचारित्वस्य एवम् अनैतिकतायाश्च वृत्तान्ताः ये भवन्ति
तेपि चार्वाकदर्शनस्यैव प्रामाण्यं प्रतिपादयन्ति इति। तथा च ययातिवृत्तान्तः, एवं कक्षिवतः जननप्रकारः, एवं चवनवृत्तान्तः इत्येवमादि अनेके वृत्तान्ताः तत्र प्रमाणं भवति। तत्र एवं जनसामान्येषु व्याप्तम् इदं दर्शनं कथमिव ज्वालामुखीवत् तत्र लोके प्रसिद्धिं गतम् इति विचारयामः। तथा च वैदिकाः पुरुषाः एव अस्य दर्शनस्य उद्भावने हेतवः इत्यपि अस्माभिः वक्तुं शक्यते। कुत इति चेत् अद्यत्वे यथा जनाः वैदिक आगमादिषु कर्मसु रताः तेन विमुखीभूताश्च सन्ति, अर्थात् तेभ्यः फलम् अप्राप्य तेन वेदवैदिकादिषु जनेषु अविश्वासवन्तः सन्ति, तथैव पुरापि काले वेदवैदिकोक्तकर्मणाम् अविश्वासेन तेषां केवलकाल्पनिकमात्रत्व अवगमनेन जनाः तेषु कर्मसु तेषु शास्त्रेषु अविश्वासवन्तः जनसामान्येषु जातिप्रदादीनां खण्डनमुखेन यत् वास्तविकं सत्त्वं भवति जीवनस्य, यत् प्रत्यक्षं तत्त्वं भवति तस्य प्रतिपादनाय प्रावर्तन्त इति। तथा च तत्र वेदोक्तकर्मभ्यः ये दुःखिताः जनाः ते एव अस्य दर्शनस्य प्रकाशाय, अस्य दर्शनस्य संसारे प्रचाराय हेतवः आसन् इति अस्माभिः वक्तुं शक्यते। तथा च यास्कोपि स्वनिरुक्ते कुत्सितनामानं ऋषिं तत्र स्मरति नास्तिकत्वेन, यस्तावत् वेदादिषु विश्वासयुक्तः नासीत्, एवमेव इन्द्रप्राणदेवतादीनां खण्डनेपि रतः आसीत् इति ज्ञातुं शक्यते। अत एव मनुनापि उच्यते नास्तिको वेदनिन्दकः इति। एवमेव अन्यदपि अत्र प्रमाणं भवति, येन चार्वाकदर्शनस्य विषये अस्माभिः ज्ञातुं शक्यते। तत् प्रमाणं भवति सांख्यं योगो लोकायतिकं चेत्यान्वीक्षिकी इति अर्थशास्त्रस्य वाक्यम्। अर्थशास्त्रस्य अनेन वाक्येनापि चार्वाकदर्शनस्य तत्र आन्वीक्षिक्या न्यायशास्त्रेण सह सम्बन्धेन तत्र प्रतिपादनं वर्तते, येन अस्य शास्त्रस्य प्रामाण्यं तदानीन्तनकालेपि आसीत् इति अस्माभिः ज्ञातुं शक्यते। अनेन अस्य दर्शनस्य आविर्कालविषये अस्माभिः अयं निश्चयः कर्तुं शक्यते यत् बृहस्पतिसूत्रादिभिः अनुपदिष्टकालेपि इदं दर्शनं भुवितले आसीत्। इदानीं वयं चार्वाकदर्शनस्य साहित्यिकग्रन्थाः ये सन्ति तेषां विषये अध्ययनं करिष्यामः। वस्तुतः अस्य दर्शनस्य अद्यत्वे ग्रन्थरूपेण प्रामुख्येन प्रतिपादकं पृथक् शास्त्रं किञ्चित् न वर्तते। अथापि यथा पूर्वं मया उक्तमासीत्, अन्येषु ग्रन्थेषु यदा चार्वाकदर्शनस्य खण्डनं क्रियते तदानीं चार्वाकानां प्रमाणत्वेन, चार्वाकानां वाक्यत्वेन यानि वाक्यानि तत्र प्रतिपादितानि सूत्ररूपाणि, यदि तानि सूत्राणि यदि सङ्गृह्णीमः तदानीम् अस्य दर्शनस्य किञ्चित् स्वरूपम् अस्माभिः ज्ञातुं शक्यते। तथा च तानि सूत्राणि प्रायः 20 सूत्राणि अस्माकं पुरस्तात् सम्प्राप्यन्ते। एवमेव तत्र षड्दर्शनसमुच्चये यद्यपि चार्वाकदर्शनं काल्पनिकं दर्शनम् इत्युक्तं, तदानीमपि क्वचित् श्लोकैः अस्य सिद्धान्तस्य चार्वाकस्य संग्रहेण प्रतिपादनं वर्तते। एवमेव सर्वदर्शनसंग्रहे तावत् अस्य दर्शनस्य ज्ञानमीमांसा, अस्य दर्शनस्य प्रमाणमीमांसा च सम्यक् विचारिता वर्तते। तथा च यानि सूत्राणि मया सङ्कलितानि सन्ति तेषां सूत्राणां विवरणं त्वेवं वर्तते। अथातः तत्त्वं व्याख्यास्यामः। पृथिव्यप्तेजो वायुरिति तत्त्वानि तत्समुदाये शरीरेन्द्रियविषयसंज्ञा तेभ्यश्चैतन्यं किन्वादिभ्यो मदशक्तिवत् शरीरेन्द्रियसङ्घात एव चेतनः क्षेत्रज्ञः काम एव प्राणिनां कारणं काम एवैकः पुरुषार्थः चैतन्यविशिष्टः कायः पुरुषः मरणमेव अपवर्गः न धर्माश्चरेत् एष्य फलत्वात् सांशयिकत्वात् को हि अबालिशो
हस्तगतं परगतं कुर्यात् वरमद्य कपोतः श्वो मयूरात् वरं सांशयिकान् निष्कात् असांशयिकः कार्षापणः प्रत्यक्षमेवैकं प्रमाणम् अनुमानम् अप्रमाणं परलोकिनो अभावात् परलोकाभावः अर्थकामौ पुरुषार्थौ दण्डनीतिरेव विद्या अन्नमेव वार्तान्तर्भवति धूर्तप्रलापस्त्रयी स्वर्गोत्पादकत्वेन विशेषाभावात् लौकिको मार्गो अनुसर्तव्यः लोकायतमेव शास्त्रम्। तत्र इमानि सूत्राणि यद्यपि संख्यया अत्यन्तं न्यूनानि अथापि अस्य दर्शनस्य स्थौल्यार्थः यः भवति तस्य प्रतिपादने समर्थान्येव सन्ति। तदा च अस्माभिः ज्ञातुं शक्यते लौकिकः मार्गः यः भवति स एव अस्माभिः अनुसर्तव्यः भवति। एवमेव पृथिव्यप्तेजो वायुरिति भूतचतुष्टयं यद्भवति तदेव अस्मिन् दर्शने तत्त्वं भवति। एवम् अर्थकामौ पुरुषार्थौ तथा च न धर्माश्चरेत् इत्यनेन धर्मरूपस्य मुहूर्तस्य अन्यदर्शनेषु प्रतिपाद्यमानस्य खण्डनं जायते। कुत इति चेत् सांशयिकत्वात्। एवं परलोकः अस्ति इत्यत्र सांशयिकत्वात् तत्र मुक्त्यादिषु यथा अन्यदर्शनेषु प्रतिपाद्यते तादृशप्रयासः न कर्तव्यः। को अद्य हस्तगतं परगतं कुर्यात् अबालिशः। यदि तादृशं कार्यं यः करोति यज्ञदानादिमुखेन स्वहस्तगतमपि परहस्तं करोति सः वस्तुतः बालिश एव स्यात्, मूर्ख एव स्यात्, अन्न एव वार्तान्तर्भवति। इत्येवमादिमुखेन ये ये अर्थाः अस्माभिः जनसामान्येषु अद्यत्वे द्रष्टुं शक्यते येषाम् अर्थानाम् उपदेशमन्तरापि अस्मासु यः बोधः जायते जनसामान्येषु यः अर्थः अस्माभिः परिलक्षयितुं शक्यते ते एव अर्थाः चार्वाकदर्शनेषु सूत्रमुखेन सङ्कलिताः सन्ति। तेन अस्माभिः सुलभ अवगमः स्यात् इत्येव बृहस्पतेः आशा स्यात् इति मन्ये। एतेभ्यः सूत्रेभ्यः एव चार्वाकदर्शनस्य या ज्ञानमीमांसा भवति, या प्रमाणमीमांसा भवति, यः चार्वाकदर्शनस्य यः आचारः भवति ते सर्वेपि अस्माभिः ज्ञातुं शक्यते। इदानीं चार्वाकदर्शनेषु यानि तत्त्वानि प्रतिपादितानि तेषां विषये अध्ययनं करिष्यामः। पृथिव्यप्तेजो वायुरिति भूतानि तत्र तत्त्वानि भवन्ति, चत्वारि एव तत्त्वानि भवन्ति। एतेभ्यः एव जगतः उत्पत्तिः परिदृश्यमानस्य भवति इत्युच्यते। तथा च आकाशः कश्चित् पदार्थः अस्ति वा भूतमस्ति वा इति चेत् न इत्येव उच्यते। कुत इति चेत् अप्रत्यक्षत्वात्। अस्मिन् दर्शने प्रत्यक्षमेकमेव प्रमाणं भवति। प्रत्यक्षातिरिक्तं यत्किञ्चित् वा भवतु तत्सर्वम् अप्रामाणिकमेव, वस्तुतः नास्त्येव इत्येव अस्माभिः अवगन्तव्यं भवति। यथा तावत् किन्वादिभ्यः मदशक्तिः जायते तद्वदेव भूतचतुष्टय संयोगविशेषेण सङ्घातविशेषेण चैतन्यम् उत्पद्यते इति अस्मिन् दर्शने उच्यते। तच्चैतन्यमेव पुरुषः। भूतचतुष्टयव्यतिरिक्तम् आत्मतत्त्वम् इत्यपि किञ्चित् न वर्तते। एतेभ्यः भूतेभ्यः एव आनवेभ्यः तत्र इन्द्रियाणाम् उत्पत्तिः भवति। इन्द्रियेभ्यः येषाम् अर्थानां बोधः भवति। चक्षुरिन्द्रियेण रूपस्य, त्वगिन्द्रियेण स्पर्शस्य, श्रोत्रेन्द्रियेण शब्दस्य इत्येवं रूपेण ये अर्थाः बुध्यन्ते ते व्यतिरिक्ताः अन्ये ये अशब्दाः, अस्पर्शाः, एवं अरूपाः, एवं अलौकिकाः ये केऽपि अर्थाः स्युः ते सर्वेपि अप्रामाणिकाः एव अस्माभिः मन्तव्याः। तथा च वह्नेः या उष्णता, सलिलस्य या शीतता इत्यादि सर्वमपि भूतादीनां स्वाभाविकमेव स्वरूपं भवति। न कश्चित् तस्य अंतरात्मा, न कश्चित् तद् अधिष्ठानदेवता कश्चित् वर्तते। स्वभावतः एव अस्य उत्पत्तिः भवति। अतः अस्माभिः ज्ञातुं शक्यते यथा किन्वादिभ्यो मदशक्तिः तद्वत् एतेभ्यः भूतेभ्यः एव अस्य सम्पूर्णस्यापि जगतः उत्पत्तिः भवति। अतः इमानि चत्वार्येव मूलभूतानि तत्त्वानि, तान्येव तत्त्वानि स्थौल्ये जगत्यपि परिदृश्यमानानि सन्ति।
तत्रैव यदा कश्चन सङ्घातविशेषः जायते एतेषां भूतानां तदानीं कश्चन पुरुषविशेषः चैतन्यं तत्र परिलक्ष्यते। यदा भूतानां विनाशः विश्लेषः जायते तदानीं तस्य चैतन्यस्य नाशः अपि अस्माभिः द्रष्टुं शक्यते। तथा च अन्यदर्शनेषु यथा उच्यते देहेन्द्रियेभ्यः विलक्षणं किञ्चित् चैतन्यं वर्तते यद् आत्मस्वरूपं वर्तते, एवं सद्रूपं वर्तते, ज्ञानस्वरूपं वर्तते इत्यादिकं सर्वम् अत्र अनङ्गीकृतमेव। वस्तुतः भूतचतुष्टयमेव शरीररूपेण परिणमते। भूतचतुष्टयस्य कश्चन विशेषसङ्घात एव पुरुषः, अत एव उच्यते चैतन्यविशिष्टः कायः पुरुषः इति। इदानीं चैतन्यविशिष्टः पुरुषः कायः इत्युक्ते पुरुषस्य स्वरूपं किम् इति अस्माभिः चिन्तनीयं भवति। यथा अन्यदर्शनेषु पुरुषः तावत् देहेन्द्रियादिभ्यः विलक्षणः, ज्ञानस्वरूपः, नित्यः इत्येवमादिरूपेण उच्यते। सः बद्धः भवति, अस्मात् दुःखात् संसारात् मुक्तये प्रयतते इत्येवमादयः ये अर्थाः प्रतिपाद्यन्ते तादृश अर्थानां प्रतिपादनम् अत्र न भवति। अत्र तावत् भूतचतुष्टयस्य यः विशेषसङ्घातः भवति स एव पुरुषः, स च अनित्यः। कुत इति चेत् शरीरस्य नाशस्तु अवश्यं भवत्येव, तेन पुरुषस्यापि नाशः भवति। केचन चार्वाकेष्वेव देहमेव आत्मानं वदन्ति। देहस्य आत्मत्वेन प्रतिपादनपराः चार्वाकाः तावत् देहात्मवादिनः। केचन चार्वाकेष्वेव इन्द्रियात्मवादिनः भवन्ति, केचन प्राणात्मवादिनः इत्येवं तत्र चार्वाकस्यैव अन्यान्यवादिनः अपि उपलभ्यन्ते। तथा च तेषां देहस्य आत्मत्वप्रतिपादने इदं व्यावहारिकं प्रमाणं तैः उपस्थाप्यते। यथा अहं स्थूलः, अहं कृशः इत्यादि व्यवहारमुखेन यत् स्थौल्यं भवति तद् देहस्यैव भवति, यत् कृशत्वं भवति तदपि देहस्यैव भवति इति व्यवहारमुखेनापि देहस्यैव आत्मत्वं साधयन्ति। तथा च अत्र अयं श्लोकः अपि तत्र प्रमाणत्वेन अस्माभिः उपस्थापयितुं शक्यते। अहं स्थूलः कृशोऽस्मीति सामानाधिकरण्यतः देहस्थौल्यादियोगाच्च स एवात्मा न चापरः। एवमेव केचन इन्द्रियात्मवादिनः भवन्ति। यथा अहं पश्यामि, अहं शृणोमि इत्येवमादिमुखेन अहमर्थः यः भवति, अहमर्थस्य तत्र इन्द्रियपरत्वेन इन्द्रियमेव आत्मा। केचन तावत् इन्द्रियसङ्घातमुखेन इन्द्रियाणां यः सङ्घातः भवति स आत्मा इति वदन्ति। प्राणस्य शरीरात् विगते सति तत्र चैतन्यस्यापि नाशात् प्राण एव आत्मा इत्यपि केचन वदन्ति। वस्तुतः मम देहः इति प्रतीत्यापि तत्र अन्ये दार्शनिकाः तावत् देहात् विलक्षणः कश्चित् वर्तते स एव आत्मपदार्थ इति साधयन्ति। तत्र तावत् तस्य प्रत्युत्तरं चार्वाकैः एवं दीयते। मम देहः अयम् इत्युक्तिः सम्भवेत् औपचारिकी। कुत इति चेत् अयं कश्चन उपचार एव। वस्तुतः मम देहः इति प्रयोगस्तु गौण एव स्यात् इति एतेषाम् आशयः। तेन यथा कथञ्चित् ते तावत् देहमेव आत्मानम् इति साधयन्ति। अतः अस्माभिः ज्ञातुं शक्यते देहे एव आत्मा, देहेष्वेव इन्द्रियाणां सत्त्वात्, देहे एव प्राणस्यापि सत्त्वात्, एतेषां भूतचतुष्टयानां कश्चन सङ्घातविशेष एव देहरूपेण परिणमितः स एव कायः, तदेव आत्मा इति अस्माभिः ज्ञातुं शक्यते। तथा च अयम् आत्मा अनित्यः, मरणानन्तरं तावत् भस्मीभूतमेव भवति। इदानीं वयं चार्वाकदर्शने ईश्वरतत्त्वम् अधिकृत्य अध्ययनं करिष्यामः। यथा तावत् दर्शनान्तरेषु उच्यते सत् परब्रह्म परमात्मा इत्यादि शब्दविशेषैः अस्य जगतः निमित्तकारणम् उपादानकारणं सहकारिकारणम् इत्येवं रूपेण यः ईश्वरः प्रतिपाद्यते तादृशः कश्चित् ईश्वरः अस्मिन् दर्शने न प्रतिपाद्यते। वस्तुतः अस्पत्तिः भूतचतुष्टयेभ्यः आणवेभ्यः एव सञ्जातः। कथं सञ्जातं, कस्य नियन्ता कश्चित् अस्ति वा इति चेत् न, स्वभावतः एव अस्य उत्पत्तिः जायते। तथा च ईश्वरः इति शब्देन कः अर्थः अत्र स्वीकर्तुं शक्यते इति चेत्
अत्र ईश्वरशब्देन देशस्य यः राजा भवति स एव अस्माभिः स्वीकर्तुं शक्यते। राजा हि परिपालयति, ये तावत् लोकस्य नाशं कुर्वन्ति तेषां दण्डनं करोति, ये तावत् लोकानुगताः जीवन्ति तेषां च लोकसिद्धः राजा हि सर्वान् परिपालयति। अतः स एव ईश्वरशब्देन उच्यते अत्र दर्शने। वह्नेः या उष्णता, सलिलस्य या शीतता सर्वं स्वाभाविकी इत्यत्र अयं श्लोकः प्रमाणं भवति। अग्निरुष्णो जलं शीतं नैवात्मा पारलौकिकः केनेदं चित्रितं तस्मात् स्वभावात् तद्व्यवस्थितिः। इदानीं चार्वाकदर्शने पुनर्जन्मसिद्धान्तः कर्मसिद्धान्तः वर्तते वा इति विचारयामः। तथा अस्मिन् दर्शने तावत् कर्मसिद्धान्तः न व्यवस्थापितः, न वा पुनर्जन्मविषये स्वीकरणं वर्तते। तत्र हि प्रसिद्धः श्लोकः भवति, यः तावत् स्पष्टं वदति, यावज्जीवेत् सुखं जीवेत्, ऋणं कृत्वा घृतं पिबेत्, भस्मीभूतस्य देहस्य पुनरागमनं कुतः। देहस्यैव आत्मत्वस्वीकरणात् नष्टस्य देहस्य पुनः कथमिव आगमनं स्यात्। यदि कश्चित् देहाद् विलक्षणः तर्हि यः मृतः सः स्वपरिवारजनैः सम्मेलनाय अवश्यमेव पुनरागच्छेत्। तादृशं किञ्चित् लोकेऽस्मिन् न दृश्यते एव। अतः तस्य पुरुषस्य जन्मान्तरप्राप्तिः इत्येवमादिविषयाः स्वयं खण्डिताः भवन्ति। दुःखसम्भिन्नस्य जगतः परित्यागः, तेन अदृष्टस्य लोकस्य प्राप्तिः इत्येवं रूपेण प्रवृत्तिः अस्माभिः नैव कर्तव्या इति चार्वाकदर्शनस्य कश्चन आधारभूतसिद्धान्तः भवति। तथा च अयं श्लोकः अङ्गनालिङ्गनाजन्यसुखमेव पुमर्थता कण्टकादिव्यथाजन्यं दुःखं निरय उच्यते। इदानीं चार्वाकदर्शने आचारस्य विषये पश्यामः। तत्र अयं श्लोकः तत्र प्रमाणं भवति। न स्वर्गो नापवर्गो वा नैवात्मा पारलौकिकः नैव वर्णाश्रमादीनां क्रियाश्च फलदायिकाः अग्निहोत्रं त्रयो वेदाः त्रिदण्डं भस्मगुण्ठनं बुद्धिपौरुषहीनानां जीविका धातृनिर्मिता। तत्र अविश्वासे तावत् चार्वाकानां वैदिकयागादिषु तत्र बहूनि कारणानि भवन्ति। चार्वाकानाम् इयम् अभिमतिः भवति, यदि पशोः हननेन यदि स्वर्गस्य प्राप्तिः भवति तर्हि कथं वा स्वपिता अत्र हन्यते। तत्र अयं श्लोकः तत्र प्रमाणत्वेन अस्माभिः उद्धर्तुं शक्यः। पशुश्चेन्निहतः स्वर्गं ज्योतिष्ठो मे गमिष्यति स्वपिता यजमानेन तत्र कस्मान्न हिंस्यते। एवमेव तत्र श्राद्धादिविषयेष्वपि अविश्वासस्य यः मूलः सिद्धान्तः भवति अयं भवति, यदि तिलतर्पणादीनां प्रदानेन यदि तृप्तिः स्यात् पितॄणां तर्हि निर्वापितस्य दीपस्य प्रज्वालनमपि स्यात्। तथा च अत्र अयं श्लोकः मृतानामपि जन्तूनां श्राद्धं चेत् तृप्तिकारणं निर्वाणस्य प्रदीपस्य स्नेहः संवर्धयेच्छिखाम् इत्येवमादिरूपेण अस्माभिः ज्ञातुं शक्यते यत् यः आचारः अन्यत्र प्रतिपादितः तादृशः आचारः वस्तुतः अनैतिकः, जनानां वञ्चनपरः एव भवति इति चार्वाकानाम् अभिप्रायः। इदानीं चार्वाकदर्शने प्रमाणानां विषये अध्ययनं करिष्यामः। चार्वाकदर्शने प्रमाणम् एकमेव प्रत्यक्षं। तत्र बार्हस्पत्यसूत्रं भवति प्रत्यक्षमेवेकं प्रमाणम् इति। तेन अस्माभिः ज्ञातुं शक्यते अस्मिन् दर्शने प्रत्यक्षमेकमेव प्रमाणमिति। तस्य प्रत्यक्षस्य किं लक्षणम् इति तु स्पष्टं नोपलभ्यते। अथापि अस्माभिः स्थौल्येन अयमर्थः एव परिकल्पयितुं शक्यते यत् इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इति। प्रत्यक्षे एव अन्येषां प्रमाणानामपि अन्तर्भावः अपि अस्माभिः कर्तुं शक्यते। साक्षादेव वदन्ति प्रत्यक्षमेवेकं प्रमाणम् अनुमानम् अप्रमाणम्। यदि अनुमानस्य अप्रामाण्ये सति तेन सम्बन्धेन अन्येषामपि प्रमाणानाम् अप्रामाण्यं स्वतः सिद्धमेव भवति। इदानीम् अध्ययनस्य निष्कर्षं पश्यामः। सर्वाण्यपि दर्शनानि स्वाधीतुः हिततमस्य प्रतिपादनाय एव प्रवर्तन्ते। तदनुगुणेनैव चार्वाकदर्शनमपि स्वस्य अधीतुः हिततममेव प्रतिपादयति। इदं दर्शनं न केनापि मुखेन
अनैतिकतायाः शिक्षणं करोति। कथमिति चेत् उपलभ्यमानेषु वार्हस्पत्यसूत्रेषु क्वचिदंशेऽपि अनैतिकतायाः शिक्षणं न वर्तते। यच्च लोके सत्यभूतं सर्वैरपि स्वीकृतं तदेव अत्र उपस्थाप्यते। अलौकिकं किञ्चित् तत्त्वजातं वर्तते इत्यादि कल्पनाः अत्र न क्रियन्ते। यद् वस्तुसत्यं, यत् सर्वैरपि स्वीकरणयोग्यं, यत् सर्वैरपि अनुभूयमानं तत्त्वं तदेव अस्मिन् शास्त्रे उपस्थाप्यते। तर्हि सर्वे अनुभूयमानस्य अर्थजातस्य कथमिव उपस्थापनं, तेन किं प्रयोजनम् इति चेत् यद्यपि एतेषु अर्थेषु वयं रताः अथापि अन्यशास्त्राणाम् अन्यदर्शनानां तत्र प्रलोभनेन भीषणेन वयम् एतेभ्यः मार्गेभ्यः विमुक्ताः सम्प्राप्तं जीवनं सुखमयं परित्यज्य दुःखरूपे जगति प्रविशामः। अतः तस्य शिक्षणम् अवश्यमेव जगति स्यात्, येन सर्वोऽपि जन्तुः सुखतरं जीवनं जीवेत इति आशया हि चार्वाकदर्शनस्य प्रवृत्तिः स्यात् इति अस्माभिः ज्ञातुं शक्यते। अन्येऽपि दार्शनिकाः एतावत् कामस्य एवम् अर्थस्य परित्यागमुखेन अलौकिकस्य सुखस्यैव सत्वं प्रामाणिकम् इति प्रतिपादयन् एतेषां परित्यागं कुर्वन्ति, तेऽपि रहसि अस्यैव शास्त्रस्य अनुकरणं कुर्वन्ति इत्यपि अस्माभिः लोके द्रष्टुं शक्यते। अतः चार्वाकदर्शनम् अपि दर्शनकोटौ प्रविशति। ये तावत् वदन्ति चार्वाकदर्शनम् अनैतिकतायाः शिक्षणं करोति, तत्सर्वं तावत् अन्यैः परिकल्पितमेव इति अस्माभिः ज्ञातव्यं भवति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। धन्यवादाः।